इदं विष्णुरविचक्रमे त्रिधानि दधे पदम् समूढमस्य भाग्योऽसुरे स्वाहा विष्णोः कर्माणि पश्यत जतो व्रतानि पस्पशे इन्द्रस्य जुजियाः सखा तद्विष्णोः परमं वदग्नो सदा पश्यन्ति सूरयः दिवीव चक्षुरादतं विभुं वेणुनादं चरन्तं दुरन्तं स्वयं लीलया गोपवेशं दधानं गवां वृन्दकानन्दनं चारुहासं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायं पूजनार्थे चरणकमलेभ्यो नमः। चन्दनं समर्पयामि त्वाङ्गन्धर्वा अखडौस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामुखधे सोमो राजाभ्युद्वान्यक्ष्मादमुच्यत चन्दनं समर्पयामि चन्दनस्योपरि अक्षतां समर्पयामि कुलायिनी घृतवती पुरन्धिः स्योने सीदसदने पृथिव्याः अभित्वा रुदरावसवो गृह्णन्त्विमा ब्रह्मपीभिः सौ भगायाश्विनाध्वर्जु साधयतामिह त्वा हरिद्रादि सकल सौभाग्यमाङ्गलिकद्रव्याणि समर्पयामि सेवन्तिका बकुलचम्बकपाटलाब्जैः पुन्नागजातिकरवीररसालपुष्पैः बिल्वप्रवालतुलसीदलमालतीभिस्त्वां पूजयामि जगदीश्वर मे प्रसीद ऋतुकालोद्भवपुष्पाणि तुलसीदलपत्राणि समर्पयामि सायङ्काले नैवेद्यः